वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मंगा पद्मनाभप्रिया अलमेल्मंगा पद्मोद्भवा पाहि अलमेल्मंगा पद्मालया पाहि अलमेल्मंगा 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 पाहि हरिप्रिये अलमेल्मंगा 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 पाहि मां पाहि अलमेल्मंगा। सुप्रसन्ना पाहि अलमेल्मंगा समुद्रतनया पाहि अलमेल्मंगा सुरपूजिता पाहि अलमेल्मंगा सरोजहस्ता देवी अलमेल्मंगा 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 पाहि हरिप्रिये अलमेल्मंगा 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 पाहि मां पाहि अलमेल्मंगा। सौभाग्यदायिनी अलमेल्मंगा सरसिजनयना अलमेल्मंगा सर्वज्ञशक्तिवे अलमेल्मंगा सर्वं सहा पाहि अलमेल्मंगा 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 पाहि हरिप्रिये अलमेल्मंगा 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 पाहि मां पाहि अलमेल्मंगा। दुःखप्रशमन अलमेल्मंगा दुष्टसंहारिणी अलमेल्मंगा शक्तिस्वरूपा अलमेल्मंगा दान्तस्वरूपिणी अलमेल्मंगा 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 पाहि हरिप्रिये अलमेल्मंगा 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 पाहि मां पाहि अलमेल्मंगा। అందరూ ఒకసారి వెంకటేశ్వర స్వామి వారికి అమ్మవారికి నమస్కారం చేసుకోండి. మీ తల్లిదండ్రులకు గురువులకు కులదైవానికి అలమేలుమంగా సమేతుడైనటువంటి వెంకటేశ్వర స్వామి వారికి నమస్కారం చేసుకోండి. అలమేలుమంగ వరద గోవింద గోవి. ప్రాణాయామ విధానం తెలిసిన వారైతే ప్రాణాయామం చేసి సంకల్ప ముద్రలో కూర్చోండి. తెలియని వారు చేతులు జోడించి స్వామికి నమస్కరిస్తూ కూర్చోండి. ప్రాణాయామ విధానం தெரிஞ்சானா ప్రాణాయామం பண்ணிட்டு సంకల్ప ముద్రలో உட்காரோ இல்லைன்னா கை கூப்பிட்டு மனசுல प्रार्थना பண்ணிக்கோங்க. प्राणायाम विधान तो प्राणायाम कीजिए और संकल्प मुद्रा में बैठिए, नहीं तो हाथों जोड़कर भगवान को प्रार्थना कर लो. शेषात्रिनादं हृदपारिजातं रमासनादं रमणीयगात्रं सुरेन्द्रनादं सुरपूजिताङ्घ्रिं श्रीवेङ्कटेशं शरणं प्रपद्ये. श्रीशुकं परमाचार्यान् श्रीमच्छुकपुरीश्वरीं पञ्चरात्रागमबोधिं पारदर्शनमाश्रये. श्रीशेषपक्षीश्वर पद्मगर्भ सेनेशादिमुखान् प्रतिबोधयन्तं श्रीपाञ्चरात्रागमशास्त्रमाद्यं विष्णुं सदाहं शरणं प्रपद्ये. गोविंद गोविंद गोविंद
अस्य श्री भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्ते श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतमे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिक्भागे कृष्णाकावेर्योर्मध्यदेशे आदिवराहक्षेत्रे सुवर्णमकरी उत्तरदिग्भागे पद्मसरोवरी तीर्थसमीपे शुकपुरी अग्रहारे वर्तमाने व्यवहारिकजाम्प्रमाणेन प्रभवादिषष्टिस्त्रीविजयाभ्युदय नाम संवत्सराणामध्ये मंगलकर विश्वावसूनाम संवत्सरे दक्षिण उत्तरायणे ग्रीष्म ऋतौ आषाढ़मासे शुक्लपक्षे द्वितीयायां शुभदिनौ वासराः भृगुवासरयुक्तायां पुनर्वसु नक्षत्रयुक्तायां श्री विष्णुयोग श्री विष्णुकरण शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभदिनौ श्री भगवदाज्ञया भगवत् प्रीत्यर्थं श्रीमन्नारायण प्रीत्यर्थम् अस्य देवदेवस्य भगवतो वासुदेवस्य श्री अपदे पुरुषोत्तमस्य अगणितानेक कल्याण गुणगणैकदानस्य अपार कारुण्य सौशील्य सौहार्द सौंदर्य वात्सल्य महोदरे जगद्रक्षणार्थम् अवतीर्णस्य श्री श्रीनिवास स्वामिनः प्रीत्यर्थं जगत्कारणभूतायाः श्री पद्मावती नायक्याः प्रीत्यर्थं राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं तस्य यजमानस्य గోత్రోద్భవస్య అందరూ మీ యొక్క గోత్రము మీ పెద్దల పేర్లు మీ పేరు భార్య పిల్లల పేర్లన్నీ కూడా ఒకసారి సంకల్పం చేసుకోండి. எல்லாரும் உங்க பேரு கோத்திரம் உங்க ஆத்துல இருக்கிறவா பேரு எல்லாமே ஒரு வாடி संकल्पम பண்ணிக்கோங்க. आपका गोत्र नाम स्मरण कीजिए, बच्चे का नाम बड़ों का नाम सभी स्मरण कीजिए, संकल्प कीजिए. చెప్పండి మమ సహకుటుంబస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం ధన కనక వస్తు వాహనాన్ అభివృద్ధ్యర్థం మహాలక్ష్మ్యాః పరిపూర్ణ కృపా కటాక్ష సిద్ధ్యర్థం. మీరు ఏదైనా సంకల్పంతో అమ్మవారికి యొక్క కళ్యాణోత్సవాన్ని సేవను చేయిస్తున్నట్లయితే ఆ యొక్క కోరికను ఒకసారి విజ్ఞాపనం చేసుకోండి. எதனால நீங்கள் இந்த கல்யாணோற்சவத்தை பண்றீங்களோ அந்த கோரிக்கையை ஒரு வாடி தயாரி விज्ञापனம் பண்ணுங்க. जिस कामना के लिए आप ये कल्याणोत्सव करिए उस कामना को माता जी को विज्ञापन कीजिए. मम मनोभीष्ट फल सिद्ध्यर्थम श्री अलर्मेल मंगा समेत श्रीनिवास परिपूर्ण कृपा कटाक्ष सिद्ध्यर्थम श्री पद्मावत्याः प्रीत्यर्थम नित्य कल्याण महोत्सवम आचार्य अनेन सहायेन कारयिष्ये. అందరూ ఒకసారి స్వామికి అమ్మవారికి నమస్కారం చేసుకోండి. అలమేలు మంగవరద గోవింద గోవింద. श्री गुरुभ्यो नमः. श्री श्रीवत्सांकितं हृदि भावयामि. भक्तजनों, सहृदयो, भागवत प्रियो एवं दर्शकों, आज के इस सुमुहूर्त पर हम तिरुचानूर क्षेत्र के श्री पद्मावती समेत श्री वेंकटेश्वर स्वामी जी के कल्याणोत्सव में आए हैं. आज हमें सौभाग्य मिला है इनके कल्याणोत्सव का साक्षीभूत बनने का. भक्तगणों, जैसे कहते हैं, श्रुत्यै नमोस्तु शुभकर्म फलप्रसूत्यै, रत्यै नमोस्तु रमणीय गुणार्णवायै, शक्त्यै नमोस्तु शतपत्र निकेतनायै, पुष्ट्यै नमोस्तु पुरुषोत्तम वल्लभायै. जैसे कहते हैं, देवी जो है साक्षात शुभत्व का रूप है. श्रुत्यै, ये जो श्रवण परंपरा है, जो वेद की परंपरा है, उसका रूप है. वैसी देवी जो है शुभकर्म फलप्रसूत्यै, शुभ कर्मों की दाता है देवी. वैसे ही
नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णोरुरुषिस्थितायै नमोस्तु लक्ष्म्यै कमलालयायै नमोस्तु दामोदरवल्लभायै। भगवत्पाद शंकराचार्य जी द्वारा विरचित कनकदारा स्तोत्र में से यह पंक्तियां हैं, जिनमें आचार्य कहते हैं नमोस्तु देव्यै भृगुनंदनायै। साक्षात महर्षि भृगु जो सप्तर्षियों में एक हैं, उनकी बेटी जो हैं, उनकी पुत्री जो हैं, साक्षात देवी महालक्ष्मी की स्वरूपिणी हैं ऐसा ये देवी पद्मावती। वैसे ही विष्णोरुरुषस्थितायै, सदा विष्णु के साथ रहने वाली, तथा लक्ष्मी कमलालयायै, साक्षात कमल स्वरूपिणी जो पद्मावती है वैसी रूपिणी, जो साक्षात पद्म सरोवर में आविर्भाव हुई है वैसी देवी दामोदर वल्लभायै। दामोदर जिसे कहते हैं प्रभु नारायण, जो कृपालु हैं, दयालु हैं, जिन्हें कहते हैं अखिलांड कोटि ब्रह्मांड नायकः, आदि अंत्यादि रहितः, वैसे प्रभु जो नमस्त्रैलोक्यनाथाय विश्वरूपाय साक्षिणे शिव ब्रह्मादि वंद्याय श्रीनिवासाय ते नमः। जैसे कहते हैं तीनों लोकों के द्वारा जो नमन कराए जाते हैं, वैसे प्रभु जो साक्षात विश्वरूप के स्वरूप हैं, वैसे प्रभु नारायण जो हैं शिवा ब्रह्मादि देवताओं द्वारा वंदनीय देवता हैं, वैसे प्रभु श्रीनिवास के रूप में यहाँ तिरुमल के शेषाचल पर्वतों पर यहाँ पर निवास करते हैं। भगवत कैंकर्य स्वरूप अर्चकों द्वारा किए जाने वाले हर एक कैंकर्य को स्वयं साक्षात यहाँ पर शालिग्राम मूर्ति बनकर स्वीकार करते हैं। वैसे प्रभु जो यहाँ पर निवास करने का प्रमाण भी मिलता है कि मायावी परमानंदम त्यक्त्वा वैकुंठमुत्तमम स्वामी पुष्करणी तीरे रमया सह मोदते। साक्षात लक्ष्मी देवी के साथ रहने के लिए प्रभु जो हैं अपना स्वीय वैकुंठ निज स्थान जो है वैकुंठ छोड़कर यहाँ पर स्वामी पुष्करणी के पास रहने आए हैं। वैसे प्रभु की अर्धांगिनी श्री देवी पद्मावती जी जो हैं यहाँ पर तिरुचानूर क्षेत्र जो गुरु स्थल माना जाता है, वैसे तिरुचानूर क्षेत्र में निवास करती हैं। सरोज, ये जो सरोवर हैं, ये जो पद्म सरोवर हैं, उसमें श्री सूर्यनारायण देव की कृपा से आविर्भाव हुई हैं। वैसी देवी आकाशराज की पुत्री बनकर स्वयं श्रीमन नारायण के स्वरूप श्री वेंकटेश्वर बालाजी से विवाह करने के लिए यहाँ पर बहुत ही उत्सुक है। नूतन वधू वर के रूप में हम यहाँ पर साक्षात ब्रह्मांड के आदि दंपति जिन्हें माने जाते हैं, आदि ये वधू वर जिन्हें माने जाते हैं, वैसे पति पत्नी यहाँ पर आकर विराजमान है। नित्य कल्याण चक्रवर्ती के रूप में प्रभु यहाँ पर विराजते हैं। नित्य कल्याण चक्रवर्ती अर्थात प्रतिनित्य प्रतिदिन जिनका कल्याणोत्सव चलता हो, वैसे देव देव परमात्मा देवों के देव श्री नारायण स्वरूप वेंकटेश्वर बालाजी यहाँ पर विराजते हैं। वैसे ही जगत जननी माता पद्मावती देवी जो हैं, ये कली के सकल दोषों का निवारण करते हुए अपने भक्त जनों पर कृपा दृष्टि से बरसाते हुए, वैसे ही ये अर्चक जनों द्वारा श्री वैष्णव आगम शास्त्रों के द्वारा की गई हर एक सेवा को स्वीकारते हुए यहाँ पे प्रभु एवं माता विराजमान है। आज भृगुवार के दिन, शुक्रवार के दिन, शुक्र ग्रह जो विलास एवं शुभत्व का स्वरूप है, वैसे शुक्रवार के दिन जो माता को बहुत ही प्रिय है, वैसे शुक्रवार के दिन अभिषेक के पश्चात माता स्वयं आकर यहाँ पर विराजती हैं प्रभु के साथ कल्याणोत्सव कराने के लिए। आचार्यगण, अर्चकगण स्वयं ब्रह्मा का स्थान वहन कर यहाँ पर आदो विश्वक्सेन आराधना, विश्वक्सेन भगवान जो साक्षात विष्णुमूर्ति के सेनाधिपति हैं, वैसे भगवान की यहाँ पर आदो पूजा करके तत्पश्चात पुण्याहवचन कार्यक्रम करते हैं, जिसमें कलश में जल में वरुण भगवान का आवाहन कर उपचार विधियां करते हैं। तत्पश्चात रक्षा सूत्रों द्वारा संकल्प यह लिया जाता है कि लोक रक्षणा प्रभु एवं माता अपने स्वीय भुज कंधों पर ले रहे हैं। ऐसे लेते हुए
हम इस महान कल्याणोत्सव जो चल रहा है इसका हम अभी साक्षीभूत बनने का सौभाग्य पाते हैं। तेन ब्रह्मविदो वयम् ऊतं ब्रह्म पुनीमहे इन्द्रस्व नीति सहमा पुनादो सोमस्वस्य वरुणस्य मीच्या यमो राजा प्रवृणाभिः पुनातुमा जातवेदामोर्जयन्त्या पुनादो भूर्भुवस्सुवः तच्छयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नस्तद्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। अग्निः देवेभ्यः अपेति अक्रापते भागधेयम् इच्छमानः तं देवाः अब्रुवन्ने उपेति नः येति वर्तस्वाहव्यं नः वः इति सः अब्रवीत् वरं ऋणैमक्यं एवाजप्रसवीयमिति वाचा प्रसवीयं जुहवन्ने इति तस्मात् अग्नये वाजप्रसवीयमिति वाचा प्रसवीयं जुह्वदीयते वाजप्रसवीयमिति वाचा प्रसवीयं जुहोति अग्निं ये वाटते भागधेयेनेति भागधेयेनासमिति अर्थयति अथो इति अभिषेक इत्यभिषेकः एव अस्या सः चतुर्दशभिरिति चतुर्दशभिः जुहोति औषधयः सप्त आरण्याः वैषाम् अवरुद्ध्या इत्यवरुद्धिः अन्नस्यान्नस्येत्यन्नस्य अन्नस्य जुहोति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवरुद्ध्या इत्यवरुद्धिः औदुम्बरेण ध्रुवेण जुहोति ऊर्ग वै उदुम्बरः ऊर्ग अन्नम् ऊर्जा एव अस्मै ऊर्जम् अन्नम् अवेति रुन्धे अग्निः वै देवानाम् अभिषिक्त इत्यभिषिक्तः अग्निचिदित्यग्निचिदे मनुष्याणाम् तस्मात् अग्निचिदित्यग्निचिदे वर्षति न धावेत् अवरुद्धमित्यवरुद्धम् हि अस्य अन्नम् इव खलु वै वर्षं यत् धावेत् अन्नाद्यादित्यन्नाद्यात् धावेत् उपावर्तेतेत्युपावर्तेत अन्नाद्यमित्यन्नाद्यम् एव अभीति उपावर्तत इत्युपावर्तते न कोषसा इति कृष्णायै श्वेतवत्साया इति श्वेतवत्सायै पयसा जुहोति अन्ना एव अस्मै रात्रिं प्रेति दापयति रात्र्या अहोरात्रे रात्रे एव अस्मै प्रत्ये इति कामम् अन्नाद्यमित्यन्नाद्यं दुहाते इति राष्ट्रभृत इति राष्ट्रभृतः जुहोति राष्ट्रम् एव अवेति रुन्धे षड्भिरिति षड्भिः जुहोति षड् वै ततवा
ऋतवः ऋतुषु एव प्रतीति तिष्ठति भुवनस्य पदे इति रथमुख इति रथमुखे पंच आहुतिरित्याहुतिः जुहोति वज्रः वै दिशः वज्रेण एव दिशः अभीति जयति अग्निचिदमित्यग्निचिदं ह वै अमुष्मिन् लोके वातः अभीति भवते वादनामानि दिवादनामानि जुहोति अभीति एव येनम् अमुष्मिन् लोके वातः भवते त्रीणि जुहोति त्रयः इमे लोकाः येभ्यः एव लोकेभ्यः वातम् अवेति समुद्रः असीनभस्वान् इति आहाय तत् वै वातस्य रूपेण एव वातम् अवेति रुन्धेः न हि एतेषाम् अन्यथा आहुतिरित्याहुतिः अवकल्पत इत्यवा कल्पते स्वर्गाय सुहागाय वै लोकाय देवरथ इति देवरथः युज्यते यत्र कूतायेति यत्र मनुष्यरथ इति मनुष्यरथः एषः खलु वै देवरथ इति देवरथः यद् अग्निः अग्निं युनक्ति सवसा घटेन इति आहायुनक्ति एव येन सहायेन युक्तः स्वर्गमिति सुहागम् लोकम् अभीति वहति यत् सर्वाभिः पञ्चभिरिति पञ्चभिः इन्द्रात् युक्तः अस्याग्निः प्रच्युत इति प्रच्युतः स्यात् अप्रतिष्ठिता इत्यप्रतिष्ठिताः आहुदय इत्याहुदयः स्युः अप्रतिष्ठिता इत्यप्रतिष्ठिताः सोमाः अप्रतिष्ठितानि इत्यप्रतिष्ठितानि उक्तानि तिस्रभिरिति तिस्रभिः प्रातःसवन इति प्रातः सवने अभीति पृथति त्रिवृते वै अग्निः यावान् एव अग्निः तां युनक्ति यथा अनसि युक्ते आधीयत इत्याधीयते एव तत् प्रतीति आहुदय इत्याहुदयः तिष्ठन्ति प्रतीति प्रतीति उक्तानि यज्ञस्य स्तोत्रे द्वाभ्याभीति पृथति तावान् वै यज्ञः यावान् अग्निसोम इत्यग्ने सोमः भौमातो वै अस्या अतः ऊर्ध्वा क्रियते यावान् एव ताम् अन्ततः अन्वारोहतीत्यनो आरोहति द्वाभ्याम् प्रतिष्ठित्या इति प्रदेशित्यैः एकया अप्रस्तुतमित्यप्रस्तुतं भवति अथ अभीति पृथति उभेति एनम् उत्तर इत्युत्तरः यज्ञः नमति अथो इति सन्दत्या प्रेति वै एषः अस्मात् लोकात् जवते यः अग्निं चिनुते न वै एतस्य अनिष्टके आहुतिरित्याहुतिः अवेति यां वै एषः अनिष्टके आहुतिमित्याहुतिम् जुहोति स्रवति वै सा तां स्रवन्तीं यज्ञः अनुपरेति भवति यज्ञं यजमानः यत् पुनश्चितिमिति पुनः चितिं चिनोते आहुतीनामित्याहुतीनां प्रतिष्ठित्या इति प्रतिष्ठित्यैः प्रतीति आहुदय इत्याहुदयः तिष्ठन्ति न यज्ञः परा भवतीति परा भवति न यजमानः अष्टौ उभेति दधाति अष्टाक्षरे अष्टा अक्षरा गायत्री गायत्रेण एव एनं छन्दसा चिनुते यत् एकादशा यत् द्वादशा जागतेन छन्दः एव येनो चिनुते न पात्कः वै नाम एषः अग्निः यत् पुनश्चितिरिति पुनः या एवं विद्वान् पुनश्चितिमिति पुनः चितिं चिनुते इति तृतीयात् पुरुषात् अन्नम् अस्ति यथा वै पुनराधेय इति पुनः आधेयः एवं पुनश्चितिरिति पुनः चितिः यः अज्ञाधेयेनेत्यग्ने न रुध्नोति सः पुनराधेयमिति पुनः आधेयं येति दत्ते यः अग्निं चित्वा न रुध्नोति सः
पुनश्चितिमिति पुनः चितिं चिनुते यते पुनश्चितिमिति पुनः चितिं चिनुते रुद्रैः अधो इति खलु आहो न चेतव्या इति रुद्रः वै एषः यत् अग्निः यथा व्याघ्रम् सुप्तां बोधयति तादृक् एव तत् अधो इति खलु आहो चेतव्या इति भागधेयेनेति भागधेयेन बोधयति तादृक् मनोः अग्निम् अचिनुत तेन नाप्नोत् सः पुनश्चितिमिति पुनः चितिम् अपश्यति ताम् अचिनुत तया वै सः आप्नोत् यते पुनश्चितिमिति पुनः चितिं चिनुते रुद्रैः चन्दच्चितमिति चन्दः चिदं चिन्वेदा पशुकामहिति पशुकामः वै छन्दागंसे पशुमानिति पशुमान् एव भवति सेनचिदमिति सेनाचिदं चिन्वेदा सुवर्गकामहिति सुवर्गकामः सेना वै वयसां प्रतिष्ठा सेना एव भूत्वा सुवर्गमिति सुवाग लोकं वदति कङ्गचिदमिति गङ्गाचिदं जन्मेदायाः कामयेता अमस्मिन् लोके स्याम् इति शीर्षन्वानिति शीर्षन्वान् एव अमुष्मिन् लोके भवति अलजचिदमित्यलजाचिदं जन्मेदा तदस्यैदमिति चतुः प्रतिष्ठा काम इति प्रतिष्ठा कामः चतस्रः दिशः दिक्षु एव प्रतीति तिष्ठति प्रभुगचिदमिति प्रभुग चिन्विता भ्रातृयवान् प्रेति भ्रातृयवान् इति भ्रातृयवान् प्रेति एव भयतः प्रभुगमित्युभयतः प्रभुगं चिन्विताया कामयेता प्रेति जाता भ्रातृयान् नुदेया प्रतीति इति एव एव जातान् भ्रातृयान् नुदते प्रतीति जनिष्यमानान् रथचक्रजिदमिति रथचक्र चिन्विता भ्रातृयवान् इति भ्रातृयवान् वज्रः वै रथः वज्रम् एव भ्रातृयेभ्यः द्रोणचिदमिति द्रोणाचिदं चिन्विता अन्नकाम इत्यन्नकामः द्रोणे वै अन्नं ह्रियते स योनिति स योनि एव अन्नम् अवेदि रुन्धे समोक्यमिति समोक्यं चिन्विता वसुकाम इति वसुकामः वसुमान् इति वसुमान् एव भवति परिचाय्यमिति परिचाय्यं चिन्विता ग्रामकाम इति ग्राम ग्रामी एव भवति श्मशानचिदमिति श्मशानचिदं चिन्विता लोक इति पितृलोके रुध्नयाम् इति पितृलोक इति पितृलोके एव रुध्नोति विश्वामित्रजमदग्नि इति विश्वामित्र तमदग्नि वसिष्ठेन अस्मद्धेतां सहायेताः विहव्या इति विहव्याः अवश्यताः उपेति अधत्ताभिवै सः वसिष्ठस्य इन्द्रियं वीर्यम् अवृङ्गायत् विहव्या इति विहव्याः इन्द्रियम् एव ताभिः वीर्यं यजमानः भ्रातृयस्य वृङ्क्तेः होतुः धिष्ठिये उपेति ददाति यजमानायतनमिति यजमान आयतनम् वै होता स्वे एव अस्मै इन्द्रियम् होता स्वे एव अस्मै आयतन इत्यायतने इन्द्रियं वीर्यम् अवेति रुन्धे द्वादश उपेति दधाति द्वादशाक्षरेति द्वादश जगति जागता वसवा अष्टावष्टावित्यष्टौ अष्टौ अन्येषु धिष्ठियेषु वेदि दधाति अष्टाशभा इत्यष्टा पशवा पशून् एवावेति रुन्धे षट् माद्जालीये षट् वै ऋतवः ऋतवः खलु वै देवाः ऋतून् एव देवान् पितॄन् प्रीणाति पवस्सा वाजसादय इति वाजा सादये इति अनुष्टुत्य
सुखे प्रतिपदिति प्रतिपदे भवति तिस्रः अनुष्टभयित्यनो शुभः तदस्वः कागत्यजः यते तिस्रः अनुष्टभयित्यनो शुभः तस्मात् अश्वः त्रिभिरिति त्रिभिः तिष्ठन्ने तिष्ठति यते चतस्रः कागत्यजः तस्मात् सर्वाणि चतुरः पदः प्रतिदधति प्रतिदधते पलायते परमा वै एषा छन्दसां यते अनष्टगित्यनो सुखे परमः ततः सोमः सोमानां परमः त्रिरात्र इति त्रिरात्रः यज्ञानां परमः श्वा पशूनां परमेण परमताम् एकविकंसमित्येकविकंसम् अहः भवति। हम दर्शकगण बहुत ही सौभाग्य पा रहे हैं। अर्चकगण द्वारा किए जाने वाले इस दिव्य मंगल विवाह विधि को कन्यादान कहते हैं, जहाँ पर माता का हाथ प्रभु के हाथ में तमा कर कहते हैं कि सकल ब्रह्मांड एवं माता की भी दायित्व आज से प्रभु ही लेंगे। वैसे ही अर्चकगण द्वारा भगवान एवं भगवती को रक्षा सूत्र बंधन, तत्पश्चात यज्ञोपवीत धारण के पश्चात मधुपर्क समर्पण, जो दधि एवं मधु का मिश्रण होता है, जो शुभत्व का रूप होता है, वह मधुपर्क का समर्पण कराकर कन्यादान के सुमुहूर्त पर कन्यादान करा रहे हैं। तत्पश्चात गोत्र, प्रभु का गोत्र एवं माता का गोत्र, वहाँ पर ब्रह्मादि ऋषियों को श्रवण कराकर कन्यादान का सुमुहूर्त करते हैं। यह विधि संपन्न कराते हैं। तत्पश्चात भगवत कैंकर्य स्वरूप मंगलसूत्र का धारण होता है, जिसमें सर्वमंगला देवी का आवाहन कर षोडशोपचार विधियां होती हैं। मंगलम भगवान विष्णु, मंगलम गरुड़ध्वज, मंगलम पुंडरीकाक्षा, मंगलायतनो हरिः। जैसे कहते हैं सर्व मंगल का स्वरूप होते हैं भगवान श्री वेंकटेश्वर स्वामी, वैसे भगवान को यहाँ पर दिव्य कल्याण महोत्सव में कन्यादान की सुवेला चल रही है। अर्चकगण पुष्प बंधन की इस दिव्य विधि को संपन्न कराए। तत्पश्चात मंगलसूत्र में सर्वमंगला देवी का आवाहन कर पूजादि विधियां करते हैं, उपचार विधियां करते हैं। विधियों के पश्चात भगवत कैंकर्य स्वरूप यह मंगलसूत्र जो है माता को पहनाते हैं। मांगल्यम तंतुनानेन लोकरक्षण हेतुना कहते हुए यह जो मंगलसूत्र है यह हम पहना रहे हैं सिर्फ और सिर्फ लोक की रक्षा के लिए, जगत कल्याण के लिए, ऐसे संकल्प लेते हुए प्रभु नारायण श्री वेंकटेश्वर भगवान मंगलसूत्र पहनाते हैं। अर्चकगण द्वारा रक्षा सूत्रों में वासुकी, आदिशेष, अनंत आदि नागों का आवाहन करके वहां पर भगवत कैंकर्य स्वरूप रक्षा का संकल्प लिए। वर्तमान में यहाँ पर आचार्यगण एवं वेद विद्वानों द्वारा वेद प्रजापति प्रजापत्यै प्रजापत्यः अश्वः एव साक्षादिति सा अक्षात् रत्नोति शक्परयः पृष्ठं भवन्ति अन्यदन्यदित्यन्यदे अन्यदे छन्दः अन्ये इत्यन्ये अन्ये वै एते पशवः एते लभ्यन्ते उत इव ग्राम्याः उत इव आरण्याः एते शक्परयः पृष्ठं भवन्ति अश्वस्य सर्वत्वायेति सर्वात्वाय पार्थुरश्ममिति पार्थुरश्मम् ब्रह्मसाममिति ब्रह्मसामं भवति रश्मिना वै अश्वः यतः ईश्वरः
वै अश्वः अयतः अप्रतिष्ठित इत्यप्रतिष्ठितः परां परापदमिति परापदं गन्तो यते पार्थुरश्ममिति पार्थुरश्मं ब्रह्मसाममिति ब्रह्मसामं भवति अश्वस्य यत्यै धृत्यै संकृतिति संकृति अच्छावाकसाममित्यच्छावाकसामं भवति उत्सन्न यज्ञ इत्युत्सन्न यज्ञः वै एषः यत् अश्वमेध इत्यश्वमेधः कः तत् वेद इति आहुः यदि सर्वः वा न वा सर्वः इति यत् संकृतिति संकृति अच्छावाकसाममित्यच्छावाकसामं भवति अश्वस्य सर्वत्वायेति सर्वत्वाया पर्याप्या इति पर्याप्यै अनन्तरायायेत्यनन्तः आयाय सर्वस्तममिति सर्वस्तमः इत्यतिरात्रः उत्तममित्युत्तमम् अहः भवति सर्वस्य आप्तिः सर्वस्य जित्यै सर्वं एव तेन आप्नोति सर्वं जयति स्थापयति इति स्थापयति यज्ञस्य सन्तत्या इति सन्तत्यै अविच्छेदायेत्यविच्छेदाय ऐन्द्राः पशवः ये मुष्कराः ऐन्द्राः सन्तः अग्निभ्य इत्यग्निभ्यः आलभ्यन्त इत्यालभ्यन्ते देवताभ्यः दधाति आग्नेयेः दृष्टुभः याज्यानुवाक्या इति याज्या अनुवाक्याः कुर्यात् यत् आग्नेयेः तेन यत् दृष्टुभः तेन ऐन्द्राः समृद्ध्या इति समृद्ध्यैः देवताभ्यः समदमिति समदं दधाति वायवे इति नियुत्पते तो परं येति लभते अग्नेः वायुः तेजसे एषः यदि लभ्यते तस्मात् यत्रियङ्गे वायुः वाति तत्रियङ्गे अग्निः स्वं एव तत् तेजः अन्विति एति यत् न नियुत्पत इति नियुत्पते स्यात् उदिति माज्येते यजमानः नियुत्पत इति नियुत्पते भवति यजमानस्य अनुन्मादायेत्यनुन्मादाय वायुमती इति वायुमतिः श्वेतवती इति श्वेतावती याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः सतेजस्त्वायेति सतेजः त्वाय हिरण्यगर्भ इति हिरण्यगर्भः समिति इति अग्रे आघारं येति घारयति प्रजापतिरिति प्रजापतिः वै हिरण्यगर्भ इति हिरण्यगर्भः प्रजापतेरिति प्रजापतेः अनुरूपत्वायेत्यनुरूपत्वाय एषा रूपाणि पशूनां प्रति येति लभ्यते यत् श्मश्रुणः तत् पुरुषाणां रूपं यत् वरः यत् अन्यतो धन्नित्यन्यतः तन्ने तत् गवां यत् अव्याः इव सभाः तत् अवीनां यत् अजः वायुः वै पशूनां प्रियं धाम यत् वायुव्यः भवति एवायेनम् अभीति सञ्जानाना इति सञ्जानानाः पशवः उपेति तिष्ठन्ते वायव्यः प्राजापत्या इति प्राजापत्याः इति आहो यत् वायव्यं कुर्यात् प्रजापतेरिति प्रजापतेः यात् यत् प्राजापत्यमिति प्राजापत्यं कुर्यात् वायोः यात् यत् वायव्यः पशुः भवति तेन वायोः नायेति यत् प्राजापत्यः प्रोढासः भवति तेन प्रजापतेरिति प्रजापतेः नायेति यत् द्वादशकपाल इति कपालः तेन वैश्वानरा तेन येति आग्ना वैष्णवमित्याग्ना वैष्णवम् एकादशकपालमित्येकादशकपालं निर्वपति वपति अग्निः सर्वाः देवताः विष्णुः एव
देवताः च एव यज्ञं च अवेत् वीरभतेः अग्निः अवमः देवतानां विष्णुः परमः यत् आज्ञा वैष्णवमित्याज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं निर्वपतीति निवपति देवताः एव उभयतः परिगृह्येति परिगृह्य यजमानः अवेति रुन्धेः प्रोडासेन वै देवाः अमुष्मिन् लोके आत्मवन् जरुणा अस्मिन् यः कामयेत अमुष्मिन् लोके रुद्ध्याम् इति सा प्रोडासं कुर्वीत अमुष्मिन् एव लोके रुध्नोति यत् अट्टाकपाल इत्यट्टाकपालः तेन आग्नेयः यत् त्रिकपाल इति त्रिकपालः तेन वैष्णवः समृद्ध्या इति तावृद्धिः यः कामयेत अस्मिन् लोके रुध्नयाम् इति सहचरं कुर्वीत अग्नेः घृतं विष्णोः तण्डुलाः तस्मात् चरोः कार्यः एव लोके रुध्नोति आदित्यः भवति यं वै अदितिः अस्याम् एव प्रतीति तिष्ठति अथो इति अस्याम् एव अधीति यज्ञम् यः वै संवत्सरमिति संवत्सरम् मुख्यम् अभृत्वा अग्निं चिनुते यथा सामी गर्भः वपद्यत इत्यवपद्यते तादृक् एव तद् आर्तिम् येति ऋच्छेते द्वादशकपालमिति द्वादशकपालं पुरस्तात् निरति वपेते संवत्सर इति संवत्सरः वै अग्निः वैश्वानरः यथा संवत्सरमिति संवत्सरम् आप्त्वा काले आगत इत्यागते विजायत इति विजायते एवम् एव संवत्सरमिति आप्त्वा काले आगत इत्यागते अग्निं चिनुते न आर्तिं येति ऋच्छति एषा वै अग्नेः प्रिया तनुः यत् वैश्वानरः प्रियाम् एव अस्य तनुवम् अवेति रुन्धे त्रीणि एतानि हविगुंसि त्रया इमे लोकाः येषां लोकानां रोहाय प्रजापतिरिति प्रजापतिः प्रजा इति प्रजाः सृष्ट्वा प्रेणा अनुप्रेत्याभ्यः पुनः सम्भवितुमिति सम्भवितुं न शक्नोति सा ब्रवीते सायाः मायितः पुनः चिनवद इति तं देवाः समिति अचिन्वन् तदा वै ते यत् समचिन्वन्निति सम् अचिन्वन् तदजित्यस्य या एवं विद्वान् अग्निं चिनुते रुध्नोति एव कस्मै काम् अग्निः चीयते इति आहो अग्निवान् इत्यग्निवान् इति वै अग्निः चीयते अग्निवान् इत्यग्निवान् एव भवति कस्मै काम् अग्निः चीयते इति आहो देवाः महावेदन् इति वै अग्निः चीयते विदुः देवाः कस्मै काम् अग्निः चीयते इति आहो गृही असानि इति वै अग्निः चीयते गृही एव भवति कस्मै अग्निः चीयते इति आहो वसुमान् इति वसुमान् असानि इति वै अग्निः चीयते वसुमान् इति वसुमान् एव कस्मै अग्निः चीयते इति आहो सप्त महापुरुषाः इति वै अग्निः चीयते त्रयः प्राञ्जः त्रयः प्रत्यञ्जः सप्तमः एतावन्तः एव येनम् अमुष्मिन् लोके उपेति जीवन्ति प्रजापतिरिति प्रजापतिः अग्निम् अतिगीषातां पृथिवी अब्रवीते नामयि अग्निं चेष्यसे अतिथि महाधक्ष्यति त्वा अतिदह्यमानेत्यतिदह्यमानावीति पापीयान् भविष्यति इति सः अब्रवीत् तथा वै अहं
करिष्यामि यथा स्वाहा नाधिधक्षतीत्यधिधक्ष्यति इति सः इमाम् अभीति अमृते प्रजापतिः स्वाहा साधयतो तया देवतया अङ्गिरस्वते ध्रुवा सीता इति इमाम् एव इष्टकां कृत्वा उवेति अधत्तानदिदाहायेत्यनतिदाहायते प्रतीति अग्निं सिन्वीता तत् अभीति मृषेते प्रजापतिरिति प्रजापतिः स्वाहा साधयतो तया देवतया अङ्गिरस्वते ध्रुवा सीता इति इमाम् एव इष्टकां श्रेयो वसीय आयत्सम्भूतं भूतं पितरस्येव प्रधानाभान् सम्भान् ज्योतिष्कागस्तेजस्वानादभग्रस्तपन्नभितपन् रोचनो रोचमान शोभन शोभमान कल्याणः వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు రంగైన విల్జామరలు వీవా మాంగళ్యలీల సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ
తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా రంభాది సతులెల్ల చేరి రంభాది సతు इति इमाम् एव इष्टकां कृत्वा उपेति धत्ते अनतिदाहायेत्यनतिदाहाय प्रजापतिरिति प्रजापतिः अकामयता प्रेति जायेय इति सहायेताम् मुख्यम् अपश्यते ताम् संवत्सरमिति संवत्सरम् अभिवह ततः वै सः प्रेति अजायत तस्मात् संवत्सरमिति वत्सरं भार्यः प्रेति एव जायते तं वसवः अब्रुवन् प्रेति त्वम् अजनिष्ठाः वयं प्रेति जायामहे इति तं वसुभ्यः प्रेति अयच्छते त्रीणि अहानि अभिभरुहोतेन त्रीणि च शतानि असृजन्त त्रयस्त्रियं शतमिति त्रयः त्रिकं शतं च तस्मात् त्र्यहमिति त्रिअहं भार्यः प्रेति एव जायते तान् रुद्राः अब्रुवन् प्रेति यूयम् अजनिध्वं वयं प्रेति जायामहे इति तं रुद्रेभ्यः प्रेति अयच्छन् तं षट् अहानि अभिभरुहोतेन त्रीणि च शतानि असृजन्त त्रयः त्रिकं शतं च तस्मात् षडहमिति षट् अहं भार्यः प्रेति एव जायते तान् आदित्याः अब्रुवन् प्रेति यूयम्
अजनिध्वं वयं प्रेति जायामहे इति तम् आदित्येभ्यः प्रेति अयच्छन्नेताम् द्वादशाहानि अभिभरोतेन त्रीणि च शतानि असृजन्ता त्रयस्त्रिगं शतमिति त्रयः च तस्मात् ते द्वादशाहमिति द्वादशाहं भार्यः प्रेति एव जायते तेन वै ते सहस्रम् असृजन्ता उखां सहस्रतमीमिति सहस्रतमीं यः एवं मुख्यं सहस्रं वेद प्रेति सहस्रं पशून् आप्नोति यजुषा वै एषा क्रियते यजुषा पच्यते यजुषा प्रीतिमुच्यते यत् उखा सा वै एषा एतर्हि यातयाम्नीति यातायाम्नि सा न पुनः प्रयुज्येति प्रायुज्या अग्नेः युक्ष्मा हि ये तव युक्ष्मा हि देवहूतमानिति देवहूतमान् इति उखायां ज्योति तेन एव येनाहं पुनः प्रेति युङ्क्ते तेन अयातयाम्नीत्ययातयाम्नि यः वै अग्निं योगे आगत इत्यागते युनक्ति युङ्क्ते इञ्जानेषु अग्ने युक्ष्व हि ये तव युक्ष्व हि देवहूतमानिति देवहूतमान् इति आहायेषः वै अग्नेः योगः तेन एव येनं युनक्ति युङ्क्ते युञ्जानेषु ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न्यङ्गे अग्निः चेतव्या उत्तानाः इत्युत्तानाः इति वयसां वै एषः प्रतिमयेति प्रतिमया चीयते यत् अग्निः यत् न्याञ्चं शिनुजात् वृष्टितः आहुतय इत्याहुतयः ऋच्छेयुः यत् उत्तानमित्युत्तानम् न पतितुं शक्नुयात् असुवर्ग्य इत्यसुवाहाग्यः अस्या स्यात् प्राचीनम् उत्तानमित्युत्तानम् यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे ओर्नाहुतिमुत्तमाञ्जुहोति सर्वं वै वोर्नाहुतिः सर्वमेवाप्नोति अथो इयं वै वोर्नाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ